श्रीगणेशावतारस्तोत्रम् आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखम् भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्य समृद्ध्यादिप्रदं भावीन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाशमालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं
चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः। व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये। अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञान ब्रह्म प्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च विज्ञानासुरनायकः। आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रका। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परम गुह्यं कथितं वत्सते लिखम्। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्य समृद्ध्यादिप्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणेशाष्टकम्। गणपतिपरिवारं चारुकेयूरहारं। गिरिधरवरसारं योगिनी चक्रचारं। भवभयपरिहार दुःखदारिद्र्यदूरं। गणपतिमभिवन्दे वक्रतुण्डावतारम्। अखिलमलविनाशं पाणिना हस्तपाशं। कनकगिरिनिकांश सूर्यकोटिप्रकाशं। भज भवगिरिनाश मालतीतीरवासं। गणपतिमभिवन्दे मानसे राजहंसं। विविधमणिमयूखैः शोभमानं विदूरैः। कनकरचितचित्रं कटङ्कदेशे विचित्रं। दधति विमलहारं सर्वदा यत्नसारं। गणपतिमभिवन्दे वक्रतुण्डावतारं। दुरितगजममन्दं वारुणीं चैव वेदं। विदितमखिलनादं नृत्यमानन्दकन्दं। दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं। गणपतिमभिवन्दे सर्वदानन्दकन्दं। त्रिनयनयुतभाले शोभमाने विशाले। मुकुटमणिसुढाले मौक्तिकानां च जाले। धवलकुसुममाले यस्य शीर्ष्णा सताले। गणपतिमभिवन्दे सर्वदा चक्रपाणिं। वपुषो वहति रूपं पीठमादौ सुदीपं। तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं। गजमितदलपद्मं संस्थितं चारुछदमं। गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदहस्तं दक्षिणं यस्य हस्तं। सदयमभयदं तं चिन्तये चित्तसंस्थं।
शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूसकगः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखम् भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्य समृद्ध्यादिप्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाशमालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं
गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूसकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्य समृद्ध्यादिप्रदं भावी न संशयः परमार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाशमालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं
वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूसकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भावी न संशयः परमार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाशमालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतभाले शोभमाने विशाले
मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्ता स सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूसकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्य समृद्ध्यादिप्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाश मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणीं चैव द्वेदं विदितमखिलनादं नृत्यमानन्दकन्दं
दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिणयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्तास सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्तास आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भावी न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकं गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाश मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं
गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिणयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुराहरन्तास सिंहवाहनगतः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्तास आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगणः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च विज्ञानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः च उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वसब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगविदृष्टे ब्रह्माणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौनभावश्च समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखम् भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भावीन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः श्रीगणेशाष्टकम् गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहार दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकांश सूर्यकोटिप्रकाशं भज भवगिरिनाश मालतीतीरवासं
गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कटङ्कदेशे विचित्रम् दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिणयनयुतभाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्ष्णा सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिं वपुषो वहति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुछदमं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदहस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थं शबलकुटिलशुण्डश्चेतुण्डद्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्तरूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां संश्रियमश्नुये।